श्री गुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः प्रभावव्याख्या। तत्र तत्तदर्थनिष्ठविषयतानिरूपकशक्तिमत्वं स्फोटत्वं तावत्पर्यन्तं पाठितं। न च शब्दस्य श्रोत्रेन्द्रियरूपप्रत्यक्षप्रमाणग्राह्यत्वात् श्रोत्रेण च वर्णातिरिक्तस्य शब्दस्य अनुभवाभावात् स्फोटासिद्धिः तदानीं वदति। ननु इदानीम् अस्माकम् अनुभवः कथं विद्यते इत्युक्ते श्रोत्रेन्द्रियेण ध्वनिः एव गृह्यते, न तु स्फोटः। एवञ्च श्रोत्रेन्द्रियेण यः गृह्यते तद्ग्रहण अनन्तरम् अर्थबोधः भवति। तर्हि ध्वनिना एव अर्थबोधः इति निर्णयः उचितः। ध्वनि अतिरिक्तस्फोटेन अर्थनिर्णयः इत्यत्र किमपि प्रमाणं नास्ति। एवञ्च ध्वन्यपेक्षया अन्यः कश्चन अर्थबोधकः इत्यत्र किं वा प्रमाणं, किं वा प्रमाणम् इति पृच्छति। लक्षणप्रमाणाभ्यां वस्तुसिद्धिः इति विद्यते। यदि एकं वस्तु तावत् सिद्ध्येत् इत्युक्ते एकं वस्तु यदि वयम् अङ्गीकुर्मः तर्हि तदर्थं किञ्चित् प्रमाणं स्यात्। किं नाम प्रमाणं? प्रत्यक्षप्रमाणम् इत्युक्ते पुरतः विद्यमानं रूपं रक्तवर्णः एव इति वदति। किं प्रमाणं? चक्षुरिन्द्रियं प्रमाणं। पुरतः विद्यमानः रसः तावत् मधुरः एव। किं प्रमाणं? रसनेन्द्रियं प्रमाणं। श्रूयमानः ध्वनिः तावत् SP बालसुब्रह्मण्यस्य एव। किं प्रमाणं? श्रोत्रेन्द्रियं प्रमाणम्। एवञ्च एकस्य वस्तुनः सिद्ध्यर्थं प्रमाणम् अपेक्ष्यते। तत्र पर्वते वह्निः अस्ति इत्यत्र किं प्रमाणम्? अनुमानं प्रमाणं। वने कञ्चन पशुं पश्यति, स च पशुः गवयः एव इति अयं वदति। कथं वदति इति पृष्टे गोसादृश्यं तत्र विद्यते। गोसादृश्यं यत्र विद्यते सः पशुः गवयः इति अन्येन केनचित् उपदिष्टम्। उपदेशेन किं ज्ञातवान्? गोसादृश्यं यत्र विद्यते सः एव गवयः इति ज्ञातवान् इति उपदेशेन ज्ञातवान्। गोसादृश्यं कुत्र दृष्टवान्? वने विद्यमानपशौ दृष्टवान्। एवञ्च गोसादृश्यं कुत्र विद्यते? तस्मिन् पशौ विद्यते इति कारणात् सादृश्यमेव किमित्युच्यते? उपमानम्। एवञ्च उपमानम् इत्युक्ते सादृश्यं प्रमाणत्वेन आश्रित्य सः पशुः गवयः इति निश्चिनोति। एवञ्च पुरतः विद्यमानः पदार्थः गवयः इत्यत्र किं प्रमाणम्? उपमानं प्रमाणम्। यागेन स्वर्गः भवति इति अयं वदति। यागेन स्वर्गः भवति इत्यत्र किं प्रमाणं? शब्दः प्रमाणं, वेदः प्रमाणं। तद्वत् स्फोटः विद्यते इत्यत्र किं प्रमाणम् इत्युक्ते ध्वनिश्रवण अनन्तरम् अर्थबोधः भवति। तर्हि ध्वनिः एव तत्र किम् अर्थबोधकः शब्दः भवितुमर्हति। ध्वनिभिन्नः कश्चन स्फोटः इति नामकः अर्थबोधकः इत्यत्र किं प्रमाणं? प्रमाणं नास्ति, अतः नाङ्गीकर्तव्यम् इति पृच्छति। किमिति? तथा इदानीं शब्दस्य श्रोत्रेन्द्रियरूपप्रत्यक्षप्रमाणग्राह्यत्वात् शब्दस्य इत्युक्ते ध्वनिरूपस्य शब्दस्य श्रोत्रेन्द्रियरूपप्रत्यक्षप्रमाणग्राह्यत्वात् एकः हेतुः। श्रोत्रेण वर्णातिरिक्तस्य शब्दस्य, अत्र तावत् अस्माभिरेव ध्वनिरूपस्य शब्दस्य इति लेखनीयं। वर्णातिरिक्तस्य शब्दस्य इत्युक्ते वर्णातिरिक्तस्य स्फोटरूपस्य शब्दस्य अनुभवाभावात् स्फोट असिद्धिः इति चेत् गौः इति च न वक्तव्यं। किं कारणं?
गौः इति एकं पदं गामानय शुक्लाम् इति एकं वाक्यम् इति एकपद एकवाक्य अनुभवस्य प्रमाणत्वात् अनुभवः प्रमाणम् इति वदति। प्रश्नः कः? स्फोट अतिरिक्तः ध्वनि अतिरिक्तः श्रोत्रग्राह्यः यः ध्वनिः सः शब्दः इति स्वीक्रियताम्। श्रोत्रेण अग्राह्यः यः स्फोटरूपः शब्दः स एव वाचकः इति इत्यत्र प्रमाणं नास्ति इति नैव अङ्गीकर्तव्यम् इति प्रश्नः। सः वदति अनुभवः प्रमाणम्। अनुभवः नाम कः? इदानीं पश्यतु, त्वदुक्तरीत्या श्रोत्रेन्द्रियेण यः गृह्यते स एव वाचकः इत्युक्ते किं भवति? श्रोत्रेन्द्रियेण गकार औकार विसर्गाः गृह्यन्ते, ते च त्रयः युगपत् न गृह्यन्ते, क्रमेण एव गृह्यन्ते। तत्र ग्रहण इत्युक्ते ग्रहणं नाम श्रवणं, श्रवणसमाप्त्यनन्तरम् अर्थबोधः भवति। कारणं समाप्तं, कार्यं जातं, तर्हि तेषाम् इत्युक्ते गकार औकार विसर्गाणां किं विसर्गेषु किं विद्यते? कारणत्वं विद्यते। अर्थबोधे तावत् कार्यत्वं विद्यते इति तावत् कार्यकारणभावः निश्चितः। परन्तु तेषां कारणत्वं न घटते। किं कारणं? योगपद्यम् इत्यादिकं न सम्भवति। परन्तु अस्माकं लोके एकं पदम् इति अनुभवः विद्यते। गौः इत्युक्ते एकस्मात् पदात् सास्नालाङ्गूलादिमत्पदार्थविषयकबोधः भवति। गामानय शुक्लां दण्डेन इत्युक्ते एकस्मात् वाक्यात् अर्थबोधः भवति इति अस्माकम् अनुभवः विद्यते। एवञ्च अनुभवः कीदृशः? पदविषयक अनुभवः। अनुभवः कीदृशः? वाक्यविषयक अनुभवः। तर्हि पदं तावत् पदविषयक अनुभवः इत्युक्ते पदत्वं कुत्र भवितुमर्हति? गौः इत्यत्र पदत्वं न भवितुमर्हति। अनुभवः अस्ति, पदम् इति एकं विद्यते इति अनुभवः अस्ति, परन्तु तादृशपदत्वं कुत्र न घटते? गौः इत्यत्र ध्वनिषु न घटते। वाक्यमिति एकं विद्यते इति अनुभवः विद्यते, परन्तु वाक्यत्वं कुत्र न घटते? कुत्र इत्युक्ते गामानय शुक्लां दण्डेन इत्यत्र तावत् वाक्यत्वं न अन्वीयात्। तर्हि अनुभवः अस्ति, किं विषये? पदविषयक अनुभवः अस्ति, परन्तु तत् पदत्वं गौः इत्यत्र न सम्भवति इत्युक्ते तदतिरिक्तः कश्चन स्यादेव। तदतिरिक्तं कञ्चन यदि वयं स्वीकुर्मः तदानीमेव तत्र पदत्वं विद्यते इति तावत् वक्तुं शक्नुमः। पदविषयक अनुभवः विद्यते, पदत्वस्य आश्रयः इदानीं ध्वनयः न सन्ति, तर्हि पदत्वस्य आश्रयः अन्यः कश्चन स्यात् इति एवं रीत्या अनुभवेन पदविषयक अनुभवः वाक्यविषयक अनुभवः इति एतदेव पदसत्त्वे वाक्यसत्त्वे च प्रमाणम्। अवगतं? गौः इति एकं पदं किञ्च कीदृशं? गौः इति एकं पदम् इति गौः इति तत्प्रति एकं पदम् इति अनुभवः विद्यते। परन्तु एकपदत्वस्य आश्रयः गौः इति ध्वनयः न भवितुमर्हन्ति, तर्हि अन्यः कश्चन इत्येव। गौः इति एकं पदं गामानय शुक्लाम् इति एकं वाक्यम् इति एकपदवाक्यानुभवस्य प्रमाणत्वात् एकपदवाक्यानुभवः प्रमाणम्। अन्यः सोऽयं ककारः सोऽयं गकारः इति प्रत्यभिज्ञायाश्च प्रमाणत्वात्। इदानीं प्रत्यभिज्ञा विद्यते। सोऽयं अवनेदाण्ड इवनो अन्निगे पातुम नावन्दा इव अस्य किं नाम? प्रत्यभिज्ञा इति नाम। प्रत्यभिज्ञा कदा भवति इत्युक्ते यदा तावत् तदुभयम् एकमेव तदानीमेव प्रत्यभिज्ञा। ரீகால்னா எப்போ வரும்? ஏற்கனவே என்ன பார்த்தியோ அதே திருப்பி பார்த்தா தான் ரீகால். ஏற்கனவே பார்த்தது வேறு, இப்போ பார்க்குறது வேறுனா ரீகால் கிடையாது. அப்போ பிரத்யபிஜ்ஞா तावत् एकविषयिणी एव प्रत्यभिज्ञा। अवगतं? सोऽयं गकारः इति तस्मिन् दिने यः गकारः सः
यः गकारः श्रुतः सः गकारः एव अयम् इदानीं श्रूयमाणः। तर्हि किं भवति, तस्मिन् दिने श्रुतः गकारः अस्मिन् दिने श्रुतः गकारः एतदुभयम् एकमेव। अवगतं वा? एकमेव इति कदा भवति, प्रत्यभिज्ञा कदा भवति, यदा तदुभयं भिन्नभिन्नं नास्ति, एकरूपमेव। तत्र एकरूपस्य पदार्थस्य सोऽयम् इति तच्छब्दवाच्यत्वम् अयम् इति इदं शब्दवाच्यत्वम् एतदुभयं कस्य पदार्थस्य सम्भवति इति पृष्टे नित्यपदार्थस्य एव सम्भवति। यदि कश्चन काश्याम् अहं देवदत्तं दृष्टवान्, स एव का देवदत्तः इदानीं यदि जीवति तदानीं तावत् सोऽयं देवदत्तः इति प्रत्यभिज्ञा भवति। काश्यां यत् इड्ली मया खादितं तदेव इड्ली इदम् इत्युक्ते अन्यः कश्चन किं पृच्छेत्, एतावत् कालं तावत् ஊசி போகலையான்னு கேட்பான், இவ்வளோ நாள் ஊசாமல் இருக்கடான்னு கேட்பான். அப்போ तर्हि परिहासस्य किं कारणं, प्रतिभिज्ञा तावत् समानविषयिनी एव भवति। इदानीं तावत् तदिड्ली अन्यते एतदिड्ली अन्यत् उच्यते, भिन्नभिन्नविषये प्रत्यभिज्ञा न भवति। तर्हि किं तदेव उभयोर्मध्ये एकं स्वीकर्तव्यं। तदेव इड्ली इदानीमपि विद्यते इत्युक्ते तर्हि किं केट्टुपोगलया इति प्रश्नः उचितः। न सः तत् इड्ली अन्यत् एतद् इड्ली अन्यत् इत्युक्ते प्रतिज्ञा एव न भवति। तर्हि प्रतिज्ञा कथं वा उच्यते लोके इत्युक्ते तत्सादृश्यम् अथवा तत्समानजातिमाश्रित्य तस्मिन् इड्ली मध्ये यत् इड्लीत्वम् इति जातिः सा एव जातिः अस्मिन्नपि इड्ली मध्ये विद्यते इति कृत्वा जातिं मनसि निधाय किं तदिदम् इड्ली सोऽयं घनापूपः इत्येवं रीत्या वक्तव्यम्। एवञ्च सोऽयं ककारः सोऽयं गकारः इति प्रतिभिज्ञा भवति। पश्यतु, यदा तावत् यत्र यत्र अस्माकम् एतादृशविषये तावत् विरोधः भवति तदानीम् उभयोः अपि यदि सत्यत्वं तर्हि तदर्थम् एकं प्रमाणं मृग्यम्, अथवा उभयोः अपि यदि प्रमाणं नास्ति तर्हि एकमेव सत्यम् अन्यत् असत्यम् इति स्वीकर्तव्यम्, अथवा प्रतिभिज्ञा एव मिथ्या इति वक्तव्यम्। इदानीं तावत् सोऽयं गकारः इति प्रत्यभिज्ञा तावत् सत्यम् इति स्वीकुरु। सोऽयं गकारः इति सर्वेषां विद्यते किल, विद्यते इति स्वीकुरु विद्यते। एवञ्च इयं प्रत्यभिज्ञा तावत् सत्यभूता इति प्रत्यभिज्ञा सत्यभूता, तर्हि एकस्य एव ककारस्य प्रतिभिज्ञाविषय ककारस्य गौः इत्यत्र गकारस्य प्रतिभिज्ञाविषयत्वं न भवति। किं कारणम् इत्युक्ते ध्वनयः अनित्याः, ध्वनयः गकारः வாங்கிக்கடானீன ध्वनयः अनित्याः இங்கே எதுவாக ध्वनिன்னு சொன்னால் எல்லாமே ஒன்று தானே, வர்ணம் சொன்னால் தானே கிளேஷம் அவனுக்கு। ध्वनयः तावत् अनित्याः, तर्हि यदि गकारध्वनिः अनित्यः तर्हि सोऽयं गकारः इति तावत् सत्यभूता प्रतिभिज्ञा न भवति। प्रत्यभिज्ञावे असत्यं சொல்ல அது வேறு, அந்த பட்சம் இல்லை। இப்போ सत्यभूता प्रतिभिज्ञा न घटते, तर्हि सत्यभूतायाः प्रत्यभिज्ञायाः किम् उपपत्तये किं स्वीकर्तव्यं, ध्वन्यपेक्षया अन्यः कश्चन। सोऽयं गकारः इत्यत्र गकारत्वेन गकारः इति ध्वनिरूपः गकारः न गृह्यते, अपि तु गकारध्वनिना यः स्फोटः अभिव्यक्तः तमादाय तावत् सोऽयं गकारः इति प्रतिभिज्ञा। एवञ्च प्रतिभिज्ञा अपि किं कुत्र प्रमाणम् इत्युक्ते स्फोटसद्भावे प्रतिभिज्ञा अपि प्रमाणं। प्रमाणं नास्ति इति पृष्टवान्, प्रमाणद्वयं प्रदर्शितवान्। शब्दस्य श्रोत्रेन्द्रियरूपप्रत्यक्षप्रमाणग्राह्यत्वात् श्रोत्रेन्द्रियेण च वर्णातिरिक्तस्य शब्दस्य अनुभवाभावात् स्फोटा सिद्धिः। गौः इत्येकं पदं गामानय शुक्लाम् इत्येकं वाक्यम् इति एकपदवाक्य अनुभवस्य प्रमाणत्वात् सोऽयं ककारः सोऽयं गकारः इति प्रत्यभिज्ञायाश्च प्रमाणत्वात्। तदनन्तरं न च वर्णविषयकत्वेनैव तदुपपत्तिः वर्णानां नानात्वेन एकत्वानुभवस्य तत्र बाधितत्वात्। तदनन्तरं पुनः सः वदति, ननु
सोऽयं गकारः सोऽयं ककारः इति लोके व्यवहारः प्रत्यभिज्ञारूपव्यवहारः विद्यते किल। सः व्यवहारः प्रत्यभिज्ञारूपव्यवहारः ध्वनिविषयकः एव स्फोटविषयकः नास्ति इति सः पुनः वदति। पुनः पुनः एवं वादेन किं भवति, विषयस्य दार्ढ्यं भवति। बहुभिः प्रकारैः एकस्यैव विषयस्य पुनः पुनः चर्चा, तदेव सः वदति। नो प्रत्यभिज्ञायाः विषयः तावत् ध्वनिः एव न तु स्फोटः इति वदति। ननु पश्यतु, यदि प्रत्यभिज्ञायाः विषयः ध्वनिः इति भवति तर्हि तत् न घटते। किं कारणं, ध्वनिः अनित्यः, तदेव अस्माभिः उक्तमेव तदेव। वर्णविषयकत्वेनैव तदुपपत्तिः, तदुपपत्तिः इत्युक्ते प्रत्यभिज्ञायाः उपपत्तिः न वर्णविषये एव इति न च, तथा न। वर्णानां नानात्वेन एकत्वानुभवस्य तत्र बाधितत्वात्। वर्णाः कथं सन्ति, नाना सन्ति। नाना सन्ति इत्युक्ते त्रयस्त्रिंशद्वर्णाः इति तन्न, गकारः एव नाना अस्ति। ध्वनि यदा तावत् ध्वनिः स्वीक्रियते, ध्वनेः उत्पत्तिः स्वीक्रियते, ध्वनेः अभिव्यक्तिः न, ध्वनेः उत्पत्तिः स्वीक्रियते, तदानीम् एक गकारः तद् नाना गकाराः भवेयुः। नाना गकाराः इत्युक्ते यस्मिन् क्षणे एकः गकारः उत्पन्नः तस्य गकारस्य कालान्तरे न उपलब्धिः, सः गकारः नश्यति, तावत् अन्यः एव एतत् समानजातीयकः अन्यः कश्चन एव स्यात्। तर्हि किम् आयातं, तर्हि सः गकारः नष्टः, अद्यतनगकारः अन्यः, तर्हि सोऽयम् इति प्रत्यभिज्ञा एव भवति। प्रत्यभिज्ञा तावत् बाधिता भवति इत्युक्ते प्रत्यभिज्ञा मिथ्या भवति। तर्हि प्रत्यभिज्ञां मिथ्यां स्वीकुर्मः वा, कश्चन वदेत् तर्हि प्रत्यभिज्ञा तावत् मिथ्या। லோகவியவகாரம் தப்பாக பேசிட்டுருக்காங்க கூட சொல்லிடலாமே. ஆனால் இந்த சாஸ்திரக்காரர்கள் பண்ணும்போது ஏதாவது உணத்தை கெட்டியாக பிடிச்சிருவோம். பிரத்யபிஜ்ஞாதாவது சத்யா அப்படின்னு சொன்னால் தான் இந்த வாதம் ஏறும். புரிஞ்சுதா? புரிஞ்சதுக்காக சொல்கிறேன் நான். இதெல்லாம் சாஸ்திரக்காரர்கள் எங்கெங்கே, எல்லா சாஸ்திரக்காரர்களும் சொல்கிறேன், எங்கெங்கெல்லாம் எந்தெந்த வாதத்தை ஸ்ட்ராங் பண்ணிக்கிறான்றதை நாம் கவனிக்கணும். वर्णानां नानात्वेन एकत्व अनुभवस्य तत्र बाधितत्वात् तस्यां प्रत्यभिज्ञायाम् एकत्वानुभवः इत्युक्ते सोऽयं गकारः नाम सोऽयं गकारः इति सोऽयं देवदत्तः इति वदामि। तत्र किं वदन्ति, तत्र सः अन्निगे इत्युक्ते तद्देश तत्कालवर्ती देवदत्तः काश्यां देवदत्तं दृष्टवान्। इदानीं मथुरायां पश्यति। 10 वर्षेभ्यः प्राक् काश्यां दृष्टः, 10 वर्षेभ्यः अनन्तरं मथुरायां पश्यति। 10 वर्षेभ्यः प्राक् यः देवदत्तः तत्र किं विद्यते, तद्देश तत्कालवर्तित्वं विद्यते। 2014 मध्ये सः देवदत्तः 2014 मध्ये आसीत्। तस्य एवञ्च स एव कालः तस्य अवच्छेदकः, काशी एव तस्य अवच्छेदिका। एवञ्च तद्देश तत्कालविशिष्टत्वं तस्मिन् देवदत्ते विद्यते। अयमिति वदामः किल, अयं तावत् मथुरायां विद्यते, 2024 मध्ये विद्यते। एवञ्च अयं कालः एतत् कालावच्छिन्नः, एतत् देशावच्छिन्नः। तर्हि तादृशविशेषणम् अड्जेक्टिव् आदाय यदि पश्यामः, सः अन्यः, अयम् अन्यः एव, कदापि एकत्वं न भवति। परन्तु अनुभवः कथं विद्यते, सोऽयम् इति अस्माकं प्रत्यभिज्ञाविषये तावत् उभयोः एकत्वेन रूपेण एव विवक्षा विद्यते, एकत्वेन रूपेणैव अनुभवः अपि अस्ति। अनुभवः एकत्वेन रूपेण भवति, परन्तु यदि विचारं कुर्मः तर्हि एकत्वेन रूपेण अनुभवः न घटते। सोऽयं सः इत्युक्ते तद्देश तत्कालवर्ती, अयम् एतद्देश एतत्कालवर्ती, एकः एव। सोऽयम् इति तावत् सः इत्यपि प्रथमाविभक्तिः एकवचनम्, अयम् इत्यपि प्रथमाविभक्तिः एकवचनं। तत्र येषां पदानां समानविभक्त्यन्तत्वम् अभेदान्वयः नामार्थानां सत्यं। तर्हि
तच्छब्दवाच्यः इदं शब्दवाच्यश्च एकः एव। तदानीं शास्त्रकारः तत् भवतु अनुभवः अस्तु, लोकः किमपि वदतु, परन्तु लोकस्य अनुभवः यदि सत्यभूतः तर्हि तत्र कश्चन परिष्कारः कर्तव्यः। यदि परिष्कर्तुं न शक्यते तर्हि अनुभवः मिथ्या इति वक्तव्यम्। अनुभवः अस्ति इति कारणादेव सत्यमिति न वक्तव्यं। कदाचित् अनुभवः अपि असत्यं भवितुमर्हति। एवञ्च विचारं कृत्वा अनुभवस्य यदि सत्यत्वं तर्हि तत्र परिष्कारः कर्तव्यः। यदि कर्तव्यः तर्हि इदानीं पश्यतु, अनुभवः तावत् कथं विद्यते? एकरूपत्वानुभवः देवदत्तस्य तत् कथं घटते? तद्देश तत्कालवर्तित्वरूपविशेषणे गृहीते, एतद्देश एतत्कालवर्तित्वविशेषणे गृहीते च एकस्मिन्नेव देवदत्ते तद्देश तत्कालवर्तित्वम् एतद्देश एतत्कालवर्तित्वम् इति धर्मद्वयं भवति वा? न भवति। किं कारणं? तदुभयं विरुद्धधर्मद्वयं, विरुद्धं। यदि तस्मिन् देशे विद्यते तर्हि अस्मिन् देशे न स्यात्, यदि अस्मिन् देशे विद्यते तर्हि तस्मिन् देशे न स्यात्। परन्तु तद्देश तत्कालावच्छिन्न एतद्देश एतत्कालावच्छिन्न देवदत्तस्य एकत्वं किं तत् न भवति। तदानीं किं कथयन्ति शास्त्रकाराः? तत्र विशेषण अंशस्य त्यागः कर्तव्यः। तद्देश तत्कालवर्तित्वम् इति वस्तुतः सः इति शब्देन तद्देश तत्कालवर्ती देवदत्तः एव उच्यते। अयम् इति शब्देन एतद्देश एतत्कालवर्ती एव देवदत्तः उच्यते। परन्तु एकस्मिन्नेव किञ्च किमुच्यते? उभयोः अपि प्रथमाविभक्त्यन्तत्वात् उभयोः एकत्वम् अभेदेन अन्वयः अपि इष्टः। तदपि पश्यतु, तदपि उभयोः अपि समानविभक्त्यन्तत्वं विद्यते इति कारणात् उभयोः अभेदान्वयः। यदि अभेदान्वयः इष्टः तर्हि तद्देश तत्कालवर्तित्वम् एतद्देश एतत्कालवर्तित्वम् एतदुभयोः एकत्र अन्वयः न भवति। किं कुर्मः इत्युक्ते विशेषणांशस्य त्यागः। ग्रहणकाले तद्देश तत्कालवर्तित्वावच्छिन्नः देवदत्तः एकः अस्माभिः दृष्टः किल? आम्। एतद्देश एतत्कालावच्छिन्न एतद्देश एतत्कालवर्तित्वावच्छिन्नत्वेन यः देवदत्तः दृश्यते विद्यते किल? आम् इति। उभयोर्मध्ये अंशद्वयं विशेषणद्वयं त्यज्यताम्। त्यक्ते सति देवदत्तः एकः एव। तदेव किं तत्र लक्षणा तत्र आश्रीयते। किं जहल्लक्षणा इति उच्यते किल? एवञ्च तस्य शब्दस्य तावत् किं देवदत्तरूपपदार्थः एव अर्थः एव गृह्यते इत्येवं वर्णयन्ति। तद्वत् प्रकृते सोऽयं गकारः तदेव किल? कुत्र आगतवान्? इदानीं किं यदि पश्यतु ध्वन्यपेक्षया स्फोटरूपपदार्थः अपि न स्वीक्रियते त्वया। प्रत्यभिज्ञा अपि सत्यभूता इति स्वीक्रियते। यदि प्रत्यभिज्ञा सत्यभूता तर्हि प्रत्यभिज्ञायाम् एकः एव विषयः भवितुमर्हति। स च एकः यदि ध्वनिरूपपदार्थः एव यदि अङ्गीक्रियते तर्हि तावत् प्रत्यभिज्ञायाम् एकः पदार्थः गकाररूपः पदार्थः विषयः न भवितुमर्हति। तथा वदन्ति। वर्णानां नानात्वेन एकत्वानुभवस्य तत्र इत्युक्ते प्रत्यभिज्ञायाम् एकत्वानुभवस्य बाधितत्वात्। तदनन्तरं वर्णसमुदायविषयकं तत् वर्णोत्पत्तेः तदभिव्यक्तेः वा क्षणस्थायित्वेन क्रमिकत्वेन च समुदाय असम्भवात्। तदनन्तरम् अन्यद्वदति उपरि। इदानीं वर्णसमुदायविषयकं तत् किमर्थम् एतद्वदति? अथवा तत्र अन्वेति, पदविषये अन्वेति, वाक्यविषये अन्वेति, परन्तु प्रत्यभिज्ञाविषये किमर्थम् इति एकवारं पश्यामः। इदानीम् अहं वदामि वर्णसमुदायविषयकं तत् इत्युक्ते तत् इति अहं तत्र पदत्वं स्वीकरोमि। पदत्वं विद्यते किल? पदत्वं कुत्र विद्यते? प्रत्येकं वर्णेषु नास्ति, अपि तु वर्णसमुदाये विद्यते। तत् वाक्यत्वं कुत्र विद्यते? प्रत्येकं वर्णेषु प्रत्येकं पदेषु नास्ति, पदमेव नास्ति। तत् त्यजता।
एकैकस्मिन्नपि वर्णे वाक्यत्वं न, अपि तु वर्णसमुदायात्मकपदसमुदायात्मके वाक्यत्वं विद्यते इति यदि स्वीकुर्मः तदानीं तावत् सर्वं सङ्गच्छते। ननु परन्तु तदित्युक्ते प्रतिभिज्ञा एव स्वीकर्तव्या किल, तदेव उक्तं। भवतु वर्णसमुदायविषये प्रतिभिज्ञा तत् कथं भवति? सोऽयं गकारः, पदे तावत् सोऽयं गकारः, सोऽयं गकारः इत्युक्ते तत् कथं न भवति? तदेव वदामः पदत्वम् उपरि तदेव वर्णोत्पत्तेः तदभिव्यक्तेः वा क्षणस्थायित्वेन। इदानीं वर्णानाम् उत्पत्तिः वा भवतु वर्णानाम् अभिव्यक्तिः वा भवतु, उत्पत्तिः इति पक्षे वर्णानाम् उत्पत्तिः इति पक्षे उत्पन्नः वर्णः अनित्यः। वर्णानाम् अभिव्यक्तिः इति पक्षे अभिव्यक्तः वर्णः अनित्यः। उत्पत्तिपक्षे तावत् गकारस्य उत्पत्तिः इत्युक्ते पूर्वं गकारः इति कोऽपि नास्ति, इदानीं प्रयत्न अनन्तरमेव गकारः उत्पद्यते, नूतनः गकारः उत्पद्यते, नूतनः गकारः नश्यति, पुनः नूतनः गकारः उत्पद्यते, पुनः सः नश्यति। पृथक् पृथक् सर्वेपि गकाराः भिन्नभिन्नाः। कस्मिन् पक्षे? उत्पत्तिपक्षे। अभिव्यक्तिपक्षे तावत् नित्यः अन्यः कश्चन गकारः विद्यते, तस्य गकारस्य अभिव्यक्तिः तावत् इदानीं प्रयत्नेन भवति। अस्मिन् पक्षे अपि नित्यभूतः वर्णः कुत्रापि तिष्ठतु, अभिव्यक्तः गकारः विद्यते किल, तादृश अभिव्यक्तगकारः अनित्यः। अभिव्यक्तत्वावच्छिन्नत्वेन रूपेण गकार अनित्यत्वमेव। तदा अन्धगकार नित्यमल्ल कादलिकट्टदु अनित्यं नान्वा अल इदु। एवञ्च इदानीं किं वर्ण न च वर्णसमुदायविषयकं तदित्युक्ते सः व्यवहारः वर्णसमुदायविषयकः इत्युक्ते वर्णोत्पत्तेः वर्णाभिव्यक्तेः वा क्षणस्थायित्वेन। वर्ण उत्पत्तिः अपि क्षणस्थायिनी, वर्णाभिव्यक्तिः अपि क्षणस्थायिनी, क्रमिकत्वेन च। एवञ्च क्रमेणैव, न केवलं क्षणस्थायिनः, क्रमेणैव। पश्यन्तु, केचन तावत् युगपत् उत्पद्य युगपत् विनश्येयुः। इदानीं तावत् ईसल् इति वयं वदामः किल, इदानीं कीटविशेषः। कदाचित् वृष्टिकालेन, वृष्ट्यारम्भकाले सायाह्ने तावत् तेषाम् उत्पत्तिः भवति। युगपत् सायङ्काले 5 वा सार्धपञ्चवादने वा सहस्रं कीटाः आगच्छेयुः। प्रातःकाले यदि पश्यामः युगपत् सर्वेपि मृताः भवेयुः। तद्विषये तावत् युगपत् सर्वेषाम् उत्पत्तिः, युगपत् सर्वेषां नाशः। वर्णानां तथा न, यद्यपि सर्वेपि वर्णाः क्षणस्थायिनः, तथापि क्रमेणैव क्षणस्थायिनः। क्रमिकत्वेन, क्षणस्थायित्वेन क्रमिकत्वेन च समुदाय असम्भवात्। एवञ्च वर्णसमुदायविषये एव सः व्यवहारः। कः इत्युक्ते पदमिति व्यवहारः। तर्हि इदं वाक्यं पूर्वत्र स्यात्, प्रत्यभिज्ञायाः प्राक् स्यात्। नपुंसकलिङ्गप्रयोगः किञ्च सम्बन्धः एव नास्ति किल, नास्ति। प्रत्यभिज्ञायाः च अस्य च सम्बन्धः नास्ति। एवञ्च तदेव पदव्यवहारः, वाक्यव्यवहारः, अयं सर्वोपि व्यवहारः। गकारम् औकारं विसर्गम् इत्येतत् सर्वं पृथक् पृथक् विषयीकृत्य यदि व्यवहारः तर्हि असाधुः। परन्तु सः सर्वः अपि व्यवहारः समुदायमाश्रित्य भवति इत्युक्ते दोषः नास्ति इति सः वदति। तं प्रति अयं वदति समुदायः इति कोऽपि न तिष्ठति भोः इति पुनः वदति। ஒரே விஷயம் தாண்டா, வேறு வேறு வியூவில் சொல்லிகிட்டே இருக்கார். கொஞ்சம் சின்ன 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 வித்தியாசம் அது. वर्णसमुदाय विषयकं च न तत् वर्णोत्पत्तेः तदभिव्यक्तेः वा क्षणस्थायित्वेन क्रमिकत्वेन च समुदाय असम्भवात्।
न च प्रत्येकवर्णानुभवभावितैः संस्कारैः संस्कृत्य सर्ववर्णविषया एका स्मृतिः जायते इति स्मृतिगतैकत्व नाम என்ன சொன்னது स्मृतिगतैकत्वमादाय तथा व्यवहारः असति बाधके एकं पदम् एकं वाक्यम् इत्यनुभवे मिथ्यात्वस्य वक्तुम् अशक्यत्वात् तदनन्तरम् इदानीं मया यदुक्तं तदेव अनन्तरं सः वदति ननु वर्णाः अनित्याः तथापि पृथक् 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 वर्णानाम् अनुभवः भवति पूर्वम् अस्माभिः सायङ्काले दृष्टं गौः इत्युक्ते प्रथमं गकार अनुभवः तदनन्तरम् औकार अनुभवः तदनन्तरं विसर्गानुभवः एतेषाम् अनुभवानां मध्ये नाम गकारानुभवस्य औकार अनुभवस्य च मध्ये किमपि व्यवधानं नास्ति कालरूपव्यवधानम् अपि नास्ति वर्णान्तररूपव्यवधानम् अपि नास्ति एवञ्च येन यद्यद्वर्णविषयक अनुभवानां मध्ये व्यवधानं नास्ति तेषाम् अनुभवानाम् अथवा तादृश अनुभवविषयीभूतानाम् एकपदत्वं सायङ्काले एकपदत्वम् इव अस्माभिः कल्पनीयम् इत्युक्ते गौः चरति इति वदामः इदानीं गौः इत्युक्ते प्रथमक्षणे गकार अनुभवः द्वितीयक्षणे औकार अनुभवः तृतीयक्षणे विसर्ग अनुभवः त्रयाणाम् अनुभवानां च मध्ये कालव्यवधानमपि नास्ति वर्णान्तरव्यवधानमपि नास्ति गौः चरति इत्युक्ते गौः इति अनन्तरं कालव्यवधानं भवति तदनन्तरं चकार अनुभवः भवति एवञ्च येषाम् अनुभवानां मध्ये व्यवधानं नास्ति तादृश अनुभवविषयीभूतानां वर्णानां तादृश अनुभवविषयीभूतैः वर्णैः कश्चन संस्कारः जायते तेन संस्कारेण या स्मृतिः भवति तादृशस्मृत्यारूढत्वेन एतेषां त्रयाणां तावत् युगपत् अवस्थितिः भवति तद्वारा स्मृत्यारूढत्वेन एकस्मृत्यारूढत्वेन समानस्मृति आरूढत्वेन रूपेण एतेषां पदत्वं वाक्यत्वं वा भवितुमर्हति सायङ्काले उक्तं स एव अन्येन वाक्येन उच्यते इतोपि किञ्चित् स्पष्टता भवति प्रत्येकवर्ण अनुभवभावितैः प्रत्येकम् इद भावितैः इति उक्तं किल तदेव भावनाख्यसंस्कारः इति उक्तं सायङ्काले प्रत्येकवर्ण अनुभवः एकैकस्मात् एकैकस्यापि वर्णस्य अनुभवः अनुभवभावितैः अनुभवेन कश्चन संस्कारः भाव्यते नाम उत्पाद्यते அந்த அனுபவமானது ஒரு சம்ஸ்காரத்தை உனக்கு மனசில் லோகமே அப்படிதான் பிரதிக்ஷணம் ஒரு அனுபவம் ஒரு சம்ஸ்காரம் ஒரு ஸ்மிருதி வந்துட்டே இருக்கும் ஞானம்தான் மொத்தமே லோகமே முழுக்க முழுக்க பிரதிக்ஷணம் ஏதோ ஒன்று பார்க்குற கண்ணில் ஒன்று வருது சம்ஸ்காரமாகிறது ஸ்மிருதியில் கொண்டு போய் அடுத்த பிரச்சனை உண்டு பண்ணுறது இதே தான் எல்லாமே ஞானன்றது ஒன்று இல்லாமல் லோகத்தில் ஒன்றும் கிடையாது எல்லா விவகாரம் ஞானத்வாரா தான் ஆயாகணும் ஆச்சா பிரத்யேக வர்ண அனுபவ பாவிதைः अनुभव उत्पन्नैः संस्कारैः संहत्य संस्कारैः एका स्मृतिः जायते அந்த எல்லா சம்ஸ்காரமும் சேர்ந்து ஒரு ஸ்மிருதி வருது எப்படா ஒரு ஸ்மிருதி भिन्न भिन्न अनुभवाः तर्हि भिन्न भिन्न संस्काराः स्मृतिः तावत् एका कथम् इत्युक्ते मया उक्ता कथा यत्र व्यवधानं नास्ति तेषां एवं भवति वा इतर पदेषु तावत् अस्य पदस्य इत्यपि न वक्तव्यम् अस्य वर्णसमुदायस्य अन्यस्य वर्णसमुदायस्य च मध्ये व्यवधानं विद्यते कालकृतं व्यवधानं विद्यते अत्र तावत् कालरूपकृतं व्यवधानं नास्ति इति कृत्वा तद् एवम् अस्माभिः அவரை என்ன இன்னும் விடமாட்டான் அவன் அதுக்கப்புறம் அனந்தமாக சொல்வான் गौः इत्यत्र तावत् गौः इति देवदत्तः वदति तदानीं तावत् प्रथमक्षणे गकार अनुभवः भवति द्वितीयक्षणे किम् औकारस्य अनुभवः स्यात् अनुभवः नाम श्रवणं स्यात् तदानीं दूरतः विष्णुमित्रः तिष्ठति तदानीं सः तु इति वदति मध्ये तु इति विद्यते तस्यापि ग्रहणं श्रुतो भवति
तर्हि वर्णान्तरव्यवधानं भवति किल इति किञ्चित् कदाचित् पृच्छेयुः। तर्हि समानकर्तृच्चरितत्वेन इति अस्माभिः वक्तव्यम्. அவ்வளோதான். இதெல்லாம் அங்கங்கே இதெல்லாம் தான் அங்கங்கே அந்தந்த சதஸில் அவளுக்கு தோணுனதை கேட்குறது. படிக்கும்போது நமக்கு தோணாது, சதஸில் தான் அது தோணும். படிக்கும்பொழுது என்ன பண்ணுறோம், பட்டனकाले तावत् ग्रन्थ पङ्क्ति अनुरोधेन एव वयं पश्यामः. पङ्क्ति अनुरोधेन एव चिन्तापि गच्छति. यतः पङ्क्त्यर्थः अस्माभिः स्वीकर्तव्यः इति निर्बन्धः विद्यते. तथा नास्ति किल. அதனால தான் அங்கே வந்து கவுத்துவிட்ட காலம் மாதிரி இருக்கும் அங்கே. इदानीं संहत्य संस्कारैः संहत्य एवञ्च सर्वेपि त्रयः संस्काराः मिलित्वा किं कुर्वन्ति, एकां स्मृतिम् उत्पादयन्ति. एवञ्च संहत्य एका स्मृतिः संस्कारैः संहत्य एका स्मृतिः जायते. तत्र सा स्मृतिः कथं विद्यते, सर्ववर्णविषया, वर्णत्रयविषया प्रकृते त्रिवर्णविषया भवति, स्मृतिः जायते इति. इदानीं किं जातं, स्मृतिगत एकत्वम्, एका एव स्मृति, स्मृतौ तावत् एकत्वं विद्यते. एवञ्च एकत्वविशिष्टस्मृतिविषयत्वं, समानस्मृतिविषयत्वं येषु अस्ति तेषां तावत् पदत्वम्. एवञ्च स्मृत्यारूढत्वेन रूपेण गकार औकार विसर्गाणां तावत् समानकालस्थायित्वं भवति. स्वरूपतः वर्णानां युगपत् स्थायित्वं युगपत् न भवति. स्मृत्या एकस्मृत्यारूढत्वेन रूपेण तेषां किं भवति, एतत् सम्भवति. जास्ति चित्र इति सः वदति. स्मृतिगतत्वे एकत्वमावे तथा व्यवहारः न च, तथापि न वक्तव्यं. किं वदति पश्यतु. तर्हि इदानीं तव कथा कथं विद्यते इति पृष्टे, एकं पदम् इति अनुभवः अस्ति लोकस्य, एकं वाक्यम् इति अनुभवः अस्ति लोकस्य. तव परिष्कारेण किं भवति, अयं तावत् एकं पदमिति अनुभवः नास्ति, एकं पदमिति स्मृतिः, एकं वाक्यमिति तावत् स्मृतिः इत्येव सिद्ध्यति. तर्हि किं भवति, अनुभवः असत्यभूतः, स्मृतिः एव सत्या. तर्हि सर्वस्यापि एकं पदमिति मम अनुभवः विद्यते इत्युक्ते तत् अनुभवः नास्ति, स्मृतिः. एतत् सर्वम् एकपदत्वेन अहं स्मरामि, एतत् सर्वं तावत् एकं वाक्यमिति अहं स्मरामि इति वक्तव्यम्. एवं नास्ति. तर्हि अनुभवस्य मिथ्यात्वं वक्तव्यं. मिथ्यात्वकथने तावत् क्लेशः नास्ति, परन्तु यदि किञ्चित् मिथ्या इति उच्यते, यदि बाधके सत्येव मिथ्यात्वं स्वीकर्तव्यम्. एतादृश अनुभवः कदापि न सम्भवति इति सिद्धे अयम् अनुभवः नास्ति, अनुभवत्वेन भ्रान्तिः विद्यते, परन्तु स्मृतिः एव इति वक्तव्यम्. असति बाधके इत्युक्ते एकं पदम् इति अनुभवः प्रकारान्तरेण यदि साधयितुं शक्यते तदानीं सः अनुभवः मिथ्या इति न वक्तव्यम्. अवगतं वा? நான் முன்னையே சொன்னேன், நான் ஸ்மிருதின்றது ஒரு தோஷண்டா சாயங்காலம் சொன்னேன், பார்த்துக்கணும். அப்போ இங்கே என்னென்ன, அப்போ சதி பாதகே ஏவ, பாதகே நாம यदि कश्चन इदानीं प्रकृति अनुभवः, एतादृश अनुभवः कदापि न सिद्ध्यति, तादृश अनुभवस्य बाधकं किञ्चित् विद्यते. किं बाधकं प्रकृते, एकं वाक्यम् इति यदि अनुभवः सत्यरूपः तर्हि तत्र बाधकं किं, त्रयाणां वर्णानां युगपत् अवस्थित्यभावः एव बाधकः. மூணு வர்ணங்களும் ஒரே சமயத்தில் இருக்க முடியாதது அப்படின்றது தான் ஒரு பதம்ன்ற அனுபவம் ஒன்றை வர விட்டாமல் தடுக்கும். புரியுதா? அந்த அனுபவம் கிடையாதுன்றது அதுதான். அப்போ பாதகம் ததேவ. एकं पदम् इति अनुभवः यदि स्वीक्रियते तत्र बाधकं किं, वर्णत्रयाणां तावत् समानकाल
सत्ताविशिष्टत्वं समानकालस्थायित्वम् इति एवञ्च त्वया किम् उच्यते स्मृतिः इति अयम् अनुभवः नास्ति स्मृतिः इति त्वया अङ्गीक्रियते अहं किं वदामि अयम् अनुभवः एव अस्तु परन्तु अस्मिन् अनुभवे विषयः अन्यः यदा गकारध्वनयः यदा विषयत्वेन स्वीक्रियन्ते तदानीमेव तद् बाधकं भवति यदि तावत् स्फोटं यदि विषयत्वेन स्वीकुर्मः तदानीं बाधकं नास्ति असति बाधके बाधकं सर्वथा अनुभवस्य बाधकम् एव अस्ति इत्युक्ते स्मृतिः अङ्गीकर्तव्या ननु स्फोटस्य अङ्गीकारे इदानीम् अनुभवस्य बाधः न भवति एवञ्च बाधः नास्ति असति बाधके बाधके असति अस्माभिः तावत् स्मृतिः नाङ्गीकर्तव्या इति अयं वदति वैयाकरणः असति बाधके एकं पदम् एकं वाक्यम् इति अनुभवे मिथ्यात्वस्य वक्तुम् अशक्यत्वात् त्वया तावत् मिथ्यात्वम् उच्यते तर्हि अनुभवः मिथ्या स्मृतिः सत्यभूता इति तन्न न च वर्णेष्वेव औपाधिकैकत्वग्रहः तादृशोपाधेः वक्तुम् अशक्यत्वात् उपाधिः खलु एकधी विषयत्वम् एकार्थबोधकारणत्वं वा तदानीं पश्यतु वर्णेष्वेव औपाधिक एकत्वग्रहः इदानीम् अयं तावत् नूतनः उपायः गकारः औकारः विसर्गः इति त्रयः भिन्नभिन्नाः एव तेषां समुदायत्वं न सिद्ध्यति एवञ्च एकत्वम् इत्युक्ते एकसमुदायगतत्वम् एकस्मिन्नेव समुदाये ते त्रयः वर्णाः सन्ति इति एकसमुदायगतत्वमपि न भवति तथापि उपाधिकृता एकत्वं तत्र विद्यते उपाधिः नाम कः इत्युक्ते यः कश्चन धर्मः तत्र वस्तुतः नास्ति परन्तु अन्यत्र विद्यते अन्यत्र विद्यमानं धर्ममादाय अन्यद्वस्तु तथा व्यवह्रियते तस्य किं नाम उपाधिः इदानीम् उदाहरणं किम् इदानीम् अत्र प्रसिद्धः विषयः अथवा एवं भवतु इदानीम् अस्मिन् प्रकोष्ठे सर्वत्र वायुः अस्ति इदानीम् एकः घटः अस्ति तदनन्तरम् एकं पात्रम् अस्ति ततः परं तावत् चषकम् अस्ति एवं विविध पात्राणि सन्ति सर्वत्र विद्यमानः वायुः तेषु पात्रेषु अपि अस्ति वा न वा अस्ति व्यवहारार्थं वयं किं वदामः घटस्य अन्तः वायुः विद्यते किल सः घटवायुः पात्रस्य अन्तः विद्यमानः वायुः पात्रवायुः पश्यतु उभयत्र भेदः अस्ति इति अहं वदामि घटवायुः विद्यते किल सः चिल् विद्यते पात्रमध्ये गतः वायुः तावत् पात्रवायुः तावत् किञ्चित् औष्ण्यं तत्र विद्यते इदानीम् एवं विविध किमपि वदति इदानीं घटवायुः पात्रवायुः चषकवायुः किं भर्जनवायुः इति एवम् उच्यते वा न वा अत्र सर्वत्र वस्तुतः घटवायुः इति कश्चन विद्यते वा न तत्र घटः विद्यते किल घटम् आदाय घटः किं करोति बहिः विद्यमानवायोः सकाशात् स्वस्य अन्तः विद्यमानं वायुं तावत् पृथक् करोति एवञ्च घटः पृथक् करोति इत्युक्ते वस्तुतः पृथक् नास्ति बहिः विद्यमानः अपि वायुः स एव घटस्य अन्तः विद्यमानः अपि वायुः स एव परन्तु घटपदार्थः किं करोति इति पृष्टे न वयं घटवायुः इति कथं व्यवहरामः इत्युक्ते घटरूप उपाधिं स्वीकृत्य घटवायुः इति वदामः घटरूप उपाधिं त्यक्त्वा यदि व्यवहर्तव्यं सर्वत्र वायुः एव इति वदामः एवञ्च वस्तुतः अन्तः विद्यमाने वायौ
घटवायुत्वम् इति किमपि नास्ति, तथापि घटम् आदाय वयं घटवायुः इति व्यवहरामः। तद्वत् गौः इत्यत्र एकपदगतत्वं नास्ति, समानपदे विद्यमानाः न सन्ति ते। तथापि उपाधिं कुत्रापि विद्यमानम् उपाधिम् आदाय वयं किं वदामः, एकपदे विद्यमानाः गकार औकार विसर्गाः इति व्यवहरामः। एवञ्च उपाधिकृतम् एकत्वं तत्र किं विद्यते, गौः इत्यत्र विद्यते इति वदति। वदामि। वर्णेषु वर्णेषु एव औपाधिक एकत्वग्रहः तादृश उपाधेः वक्तुम् अशक्यत्वात्। इदानीं तावत् उपाधिकृत एकत्वम् इति उच्यते किल। प्रकृते घटम् उपाधित्वेन स्वीकृत्य घटवायुः इति व्यवहारः। वायुः इति ज्ञानार्थम् उक्तवान्। शास्त्रेषु आकाशः, घटाकाशः, मठाकाशः, पटाकाशः इत्येवम् आकाशः उच्यते। किञ्चित् तदपेक्षया किञ्चित् आकाशविषये अस्माकम् अतीव परिचयः नास्ति इति वायुमिति उक्तवान्। भवतु। इदानीं तत्र तावत् उपाधिः कः, घटः। अत्र उपाधिः कोऽपि अस्ति वा, नास्ति। तादृश उपाधेः वक्तुम् अशक्यते, नास्ति। कः वस्तुतः किं वा वक्तुम्, अनुभवः इति। अनुभवविषये पुनः मया यदुक्तं तत्सर्वम् इत्युक्ते तत्र येषां वर्णानां मध्ये किं व्यवधानं नास्ति, तादृशवर्णविषयक अनुभवः। किञ्च पश्य, अनुभवपर्यन्तमेव वयं वक्तुं शक्नुमः। अनुभवात् यदि संस्कारः जायते, संस्कारात् यदि स्मृतिः जायते, तर्हि तत्सर्वं भिन्नभिन्नमेव। மறுபடியும் அந்த கதைகள்லாம் வரும். அப்போ உபாதி மாதாய ஏகத்துவம் வக்தும் ந சக்கியते, यतः तादृश उपाधिः नास्ति इति वदति। त्वया कः उपाधिः इति प्रश्नः कृतः। उपाधिः नास्ति, तादृश उपाधेः वक्तुम् अशक्यत्वात्। उपाधिः खलु एकधीविषयत्वम् एकार्थबोधकारणत्वं वा तद्वदति। उपाधिः कीदृशः, एकधीविषयत्वम् इत्युक्ते समधी शब्देन ज्ञानम्, अनुभवः। अनुभवः अपि ज्ञानमेव, अवगतं वा। अनुभवः नाम ज्ञानमेव। ज्ञानं बहुविधं, ज्ञानं बहुविधम्। अनुभवरूपज्ञानं, स्मृतिरूपज्ञानं, प्रत्यभिज्ञारूपज्ञानं, तद्वत् प्रत्यक्षरूपं ज्ञानम्, अनुमितिरूपं ज्ञानम्, उपमितिरूपं ज्ञानं, शाब्दरूपं ज्ञानम्, एवञ्च अनुपलब्धिरूपं ज्ञानम्, अर्थापत्तिरूपज्ञानम्, एवञ्च ज्ञानं बहुविधं, सर्वं ज्ञानमेव तत्र। एवञ्च उपाधिः खलु एकधीविषयत्वम् इत्युक्ते एक अनुभवविषयत्वमेव उपाधिः। अत्र उपाधिः खलु एकधीविषयत्वम् एकार्थबोधकारणत्वं वा, एकार्थबोधकारणत्वं वा इत्युक्ते तत्र कम्बुग्रीवादिमत् पदार्थविषयकबोधकारणत्वं कुत्र अस्ति, गकार औकार विसर्गेषु मिलित्वा अस्ति इति वक्तव्यं। यदि तदर्थं कश्चन अपेक्षते स एव उपाधिः। वस्तुतः एते सर्वे कथं सन्ति, भिन्नभिन्नाः सन्ति। एतेषु सर्वेषु मिलित्वा एकार्थबोधकत्वं यदि स्यात्, एतेषु तदेव किमिति उपाधिः इति वक्तव्यः। स एव उपाधिः खलु एकधीविषयत्वम् एकार्थबोधकारणत्वं वा। अवगतम्? एकधीविषयत्वम् इत्युक्ते अर्थे एकज्ञानविषयत्वं कुत्र, अर्थेषु। गौः इति शब्दे उक्ते तत्र कम्बुग्रीवादिमत् पदार्थविषयकज्ञानं भवति। स च पदार्थः एकस्मिन्नेव बोधे विषयः भवति। एवञ्च एकधी विषयत्वम् इत्युक्ते गौः इति पदेन यत् या धीः जाता, तादृशधीविषयत्वं तावत् यदि कम्बुग्रीवादिमत् पदार्थे अस्ति, तर्हि उपाधिः कुत्र स्यात्, कम्बुग्रीवादिमत् पदार्थे स्यात् अर्थविषये।
शब्दविषये यदि वक्तव्यं तर्हि एतद् किमिति कारणपर्यन्तं समा एकार्थबोधकारणत्वम् एकार्थः कः कम्बुग्रीवादिमान् एकार्थबोधः तद्विषयकज्ञानं तत्प्रति कारणत्वं कुत्र विद्यते शब्दे हे प्रकृते एतद् अनन्तरमेव गकार उकार विसर्गेषु अवगतं वा एवञ्च उपाधिः नाम शब्दे स्वीकर्तव्यः अथवा अर्थे स्वीकर्तव्यः अर्थे स्वीकारपक्षः एव कः प्रथममुक्तः एकधीविषयत्वम् अर्थे तावत् एकार्थबोधकारणत्वं शब्दे तथा हि चरमवर्णप्रत्यक्षानन्तरं बोधदर्शन अन्यथानुपपत्या नानावर्णविषयकसंस्कारकल्पनया एका स्मृतिः कल्प्यते इति एकस्मृतिरूपधीविषयत्वस्य उपाधेः सत्त्वेन एकत्वं वाच्यं तच्च न सम्भवति एकधीविषयाणां शशकुशपलाश नामर्दा नाಳೆ பார்க்கலாமா? ஸ்ரீ குருभ्यो நமः.